हरे कृष्ण अथ अथैक दशोऽध्यायः विश्वरूप दर्शनयोग विश्वरूप अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तवचस्तेन मोहोऽय विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतत्तथात्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यपुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर तत्त्वमेतुं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रश नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्तान् जगत्कृष्णं पश्चाद्य सचराचर मम देहे गुडाकेश यच्चान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरिदर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोत्तरयुतम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तविश्वतोमुखं दिवसूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्ण प्रविभक्तमनेकदा अवश्य देवदेवस्य शरीरे पाण्डवस्तथा सविस्मयाविष्टो हृष्टरो मादनञ्जय प्रणम्य शिरसा देव कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घा ब्रह्माणमीशा कमलासनस्थो ऋषीश सर्वान् दुर्गांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं च अग्निनं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समुद्रत् दीप्तानलार्कच्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानं त्वमव्ययः शाश्वतधर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमन्तवीर्यम् अनन्तबाहु शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशवक्त्रं सतेजसा विश्वमिदन्तपन्तं द्यावा पृथिव्यैर्तमन्तरं मे व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रान्तवेदं लोकत्रयं प्रथितं महात्मन् अमीहि त्वं शूरसङ्गा विशन्ति केचित् भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा मोक्षसिद्धसङ्गा कुर्वन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्र विद्यावासवो ये च सत्य
विश्वेश्विनो मरुतश्च स्मपाश्च गन्धर्व यक्षासुरसिद्धसङ्ग वीक्षन्ते तां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुधरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यक्ताननं दीप्तविशालनेत्रम् दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न भिन्दामि शमं च विष्णु दंष्ट्राकरालानि च ते मुखानि दृष्टैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश तगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्रा सर्वैः सहैव वनपालसंगे भीष्मद्रोण सूतपुत्रास्तथासो सहस्मदीयैरपि योधमुख्ये उक्तानिकेतुरमानाभिसन्ति दंष्ट्राकरालानि भयानकानि केचिदुर्लग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गे यथा नदीनां बहवोऽम्बुवेगा समुद्रमेवाभिमुखा तथा तवामि नरलोकवीर विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगा लेलीयसे ग्रासमानः समन्ता लोकान् समग्रान् वदनैर्ज्वलति तेजोभिरापूर्य जगत् समग्र भासस्तवोग्रा प्रतिपन्ति विष्णु अख्याहि मे को भवानुग्ररूप नमस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमात्रं न हि प्रजानामि